ब्राह्मणे गजं ब्राह्मणं जनयन्तः देवा अग्रे तदब्रुवन् देवं ब्राह्मणो विद्यात् तद्देवा तन्वते रेज्जते लक्ष्मेश्च पत्न्योः अहोरात्रे पार्त्वे नक्षत्राणि रूपम् अत्तिनों व्याप्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणाम् अकत्रशीर्णं देवं विद्वाट्टं विद्वदं भुवं विद्वल्नारायणं देवभट्टरं परमं पथं विद्वतः परमान् नित्यं विद्वल्नारायणं हरिं विद्वमे वेदं वरुणस्तद्विच्चमुपजेपते पतिं विद्वस्याग्ने त्वरगुं सा त्वदगुं शिवमच्युतं नारायणं महाज्ञेयं विद्मा मानं पराहिणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्म तत्त्वन्नारायणपरः विरोध्यादाध्यानं नारायणपरः यच्च किञ्चिज्जगत्सर्वं दृश्यते त्रोगतेभिवा अन्तर्भगिच्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमं व्ययं कविगुं समुद्रेन्द्रं विद्वसम्भुवं पद्महोतप्रतीकातकं पृथिवीं ध्याभृतो मुखम् अतो रिट्याभितस्यां तेनाभ्यामुभरि तिष्ठति। ॐ शान्तिः शान्तिः शान्तिः। हर नमः पार्वतीपतये। स्वामिये शरणमय्यप्पा। Devotees, let's give a very big round of applause for the